शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। सर्वभक्ताभ्यां बलं ज्ञानप्रदाय च नमोऽस्तुते। सर्वभक्तानां क्लेशहरं शुभकार्यकं नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। इन्द्रियाणां शामकं सूर्यभक्षकः नमोऽस्तुते। अनेकरूपं गृहीत्वा देवपूजकः नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। पीडितानां रक्षकः सशक्तिकरणं नमोऽस्तुते। भक्तानां रक्षकः असुरहन्ता नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। रावणस्य कुलविनाशकः वानरराजः नमोऽस्तुते। सर्वव्याधिनाशकः अञ्जनीपुत्रः नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। लक्ष्मणस्य प्राणरक्षकः चतुर्पक्षीय नमोऽस्तुते। अहङ्कारनाशकः वानरप्रमुख नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। सर्वभक्ताभ्यां बलं ज्ञानप्रदाय च नमोऽस्तुते। सर्वभक्तानां क्लेशहरं शुभकार्यकं नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। इन्द्रियाणां शामकं सूर्यभक्षकः नमोऽस्तुते। अनेकरूपं गृहीत्वा देवपूजकः नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। पीडितानां रक्षकः सशक्तिकरणं नमोऽस्तुते। भक्तानां रक्षकः असुरहन्ता नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते।
एकादशं रुद्रावतारं नमोऽस्तुते। रावणस्य कुलविनाशकः वानरराजः नमोऽस्तुते। सर्वव्याधिनाशकः अञ्जनीपुत्रः नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। लक्ष्मणस्य प्राणरक्षकः चतुर्पक्षीय नमोऽस्तुते। अहङ्कारनाशकः वानरप्रमुख नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। सर्वभक्ताभ्यां बलं ज्ञानप्रदाय च नमोऽस्तुते। सर्वभक्तानां क्लेशहरं शुभकार्यकं नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। इन्द्रियाणां शामकं सूर्यभक्षकः नमोऽस्तुते। अनेकरूपं गृहीत्वा देवपूजकः नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। पीडितानां रक्षकः सशक्तिकरणं नमोऽस्तुते। भक्तानां रक्षकः असुरहन्ता नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। रावणस्य कुलविनाशकः वानरराजः नमोऽस्तुते। सर्वव्याधिनाशकः अञ्जनीपुत्रः नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते। शिवस्य एकादशं रुद्रावतारं नमोऽस्तुते। लक्ष्मणस्य प्राणरक्षकः चतुर्पक्षीय नमोऽस्तुते। अहङ्कारनाशकः वानरप्रमुख नमोऽस्तुते। नमस्तुभ्यं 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 नमोऽस्तुते।